ॐ ऐं ह्रीं क्लीं पीताम्बरदेव्यै नमः शिरो मे पातु ऐं ह्रीं श्रीं क्लीं पातु ललाटकं सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकध्वजम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहे द्वन्द्वं सदा जिह्वाम् पातु शीघ्रं वचो मम कण्ठदेशम् मनः पातु वाञ्छतं बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा पातु सर्वदा अष्टाधिकचत्वारिंशत् दण्डाध्याबगलामुखी रक्षां करोतु सर्वत्र गृहिणे मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजसदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुग्मगम् जानने सर्वदुष्टानाम पातुमे मे वाचं मुखं पदापादं पादं परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेत् च पार्धोदं सर्वदा पातु बुद्धिं पादतले मम पदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचमे सदा सर्वाङ्गं प्रणमपातु स्वाहारो मानिमेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु कौमारी पश्चिमे पातु वायव्यें चापि राजिता वाराहि च उत्तरोष्टे पातु न सिंहं वपुः ऊर्ध्वं पातु महालक्ष्मी पातालेशारदावतु अष्टो शक्तयः पाण्डु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजारक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्येकथितम् दिवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरं शूरं शतायुषम् निर्धरो धनमाप्नोति कवचस्याय पाठतः जपित्वा मन्त्रराजन्तु ध्यात्वा श्रीबलामुखिम् पठेदिदं हि कवचम् निशानां नियमावतु यः यतत्कामयते कामम् माध्याह्ने साधये महीतले तत ततः सप्तरात्रे सप्तरात्रेण शङ्करी गुरुन् धात्वा सुराम् पीत्वा शक्ति शक्तिसमन्वितः कवचं यः पठेद्देवि तस्यासाधं च किञ्चन यं ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् नवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालीन हरिद्रया लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुम् एकविं शद्धतिं यात् कवचं सहस्रदगं पठित्वा पठते तु कवचं चातुर्थिकं दिवांशरम् स्तम्भजायते षत्वो नात्रकार्याविचारण विवादे विजयं तस्य सङ्ग्रामे जयमाप्नुयात् श्मशाने च भयं नास्ति कवचं स प्रभावतः नवनीतं चाभिमन्त्रस्य स्त्रीणां महेश्वरी बन्धायां जायते पुत्र विद्याबलसमन्वितः ॐ नम इति ॐ ऐं ह्रीं क्लीं पीताम्बरदिव्यै नमः शिरो मे पातु ऐं ह्रीं श्रीं क्लीं पातु ललाटकं सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकध्वजम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहे द्वन्द्वं सदा जिह्वां पातु शीघ्रं वचो मम कण्ठदेशं मनः पातु वाञ्छतम् बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा पातु सर्वदा अष्टाधिकचत्वारिंशत् दण्डाध्या बगलामुखी रक्षां करोतु सर्वत्र गृहिणे मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजसदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुग्भगम् जानुनी सर्वदुष्टानाम पातु मे सर्वपञ्चदं वाचं मुखं पदापादं पादं षड्वर्णां परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया मम जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेत् च पार्धोदं सर्वदा पातु बुद्धिं पादतले मम पदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचमे सदा सर्वाङ्गं प्रणमपातु स्वाहारो मानिमेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु कौमारी पश्चिमे पातु वायव्ये चापि राजिता वाराही च उत्तरोष्टे पातु न हिंसिंहं वपुः ऊर्ध्वं पातु महालक्ष्मी पाताले रदावतु अष्टो शक्तयः साधु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजारक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्येकदितम् देवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरम् शूरम् शतायुषम् निर्धरो धनमाप्नोति कवचस्याय पाठतः जपित्वा मन्त्रराजन्तु ध्यात्वा श्रीबलामुखिं पठेदिदं हि कवचं निशानाम नियमावतु यः यदत्कामयते कामम् माध्याह्ने साधये महीतले तत ततः सप्तरात्रे सप्तरात्रेण शङ्करि गुरं धात्वा सुराम् पीत्वा रात्रौ शक्ति समन्वितः कवचं यः पठेद्देवि तस्यासाधं च किञ्चन यं ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रेऽनवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालेन हरिद्रया। लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुम् एकविंशद्धतिं यात् कवचं सहस्रदगं पठित्वा पठदेतु कवचम् चतुर्थिकं तिवावहरं स्तंभयं जायते शत्त्वो नात्रकार्या विचरणं विवादे विजयंतस्य সংগ্রামে जजमाप्नो जात स्मशाने च भयं नास्ति कवचंस प्रभावतः नवनीतं चाभिवंत्रस्य श्रीनाम दद्या महेश्वरी बन्धायां जायते पुत्र विद्या बलसमन्वितः ॐ नमः इति ॐ ऐं ह्रीं क्लीं पीताम्बरदेव्यै नमः शिरो मे पातू ऐं ह्रीं श्रीं क्लीं पातुललाटकं सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकध्वजम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहे द्वन्द्वं सदा जिह्वाम् पातु शीघ्रं वचो मम कण्ठदेशम् मनः पातु वाञ्छतम् बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा हृदयम् पातु सर्वदा अष्टाधिकचत्वारिविंशत् दण्डाध्या बगलामुखी रक्षां करोतु सर्वत्र गृहिणे मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु सदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुग्भगम् जानने सर्वदुष्टानाम पातुमे मे सर्वपञ्चदं वाचं मुखं पदापादं पादं परमेश्वरी जङ्घायुग्मे सदा पातु बगलारिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेति च सर्वदा पातु बुद्धिं पादतले मम पदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचिमे सदा सर्वाङ्गं प्रणमपातु स्वाहारो मानिमेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु कौमारी पश्चिमे पातु वायव्ये चापि राजिता वाराहि च उत्तरोष्टे पातु नारिंसिंहं वपुः ऊर्ध्वं पातु महालक्ष्मी शारदावतु अष्टो शक्तयः पान्तु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजारक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्येकथितम् देवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरम् शूरं शतायुषम् निर्धरो धनमाप्नोति कवचस्याय पाठतः जपित्वा मन्त्रराजन्तु ध्यात्वा श्रीबलामुखिं पठेदिदं हि कवचं निशानां नियमावतु यः यतत्कामयते कामम् माध्याह्ने साधये महीतले तत ततः सप्तरात्रेण शङ्करि गुरं धात्वा सुराम् पीत्वा रात्रौ शक्ति समन्वितः कवचं यः पठेद्देवि तस्यासाधं च किञ्चन यम् ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रेऽनवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालेन हरिद्रया लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुं एकविंशतिं यात् कवचम् सहस्रदगम् पठित्वा पठदेतु कवचम् चातुर्थिकं चिबांशरम् स्तम्भजायते षत्व नात्रकार्याविचारण विवादे विजयं तस्य सङ्ग्रामे जयमाप्नुयात् च भयं नास्ति कवचं स प्रभावतः नवनीतं चाभिमन्त्रस्य स्त्रीणां दद्यामहेश्वरी बन्धायां जायते पुत्र विद्याबलसमन्वितः ॐ नम इति ॐ ऐं ह्रीं क्लीं पीताम्बरदिव्यै नमः शिरो मे पातौ ऐं ह्रीं श्रीं क्लीं लला श्री, पातु ललाटकम् सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकद्वयम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहि सदा जिह्वाम् पातु शीघ्रं वचो मम कण्ठदेशम् मनः पातु बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा हृदयं पातु सर्वदा अष्टाधिकचत्वारिंशत् दण्डाध्या बगलामुखी रक्षां करोतु सर्वत्र गृहिण्ये मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजसदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुग्भगम् जानने सर्वदुष्टानाम पातुमे मे सर्वपञ्चदं वाचं मुखं पदा परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेति च सर्वदा पातु बुद्धिं पादतले मम पदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचिमे सदा सर्वाङ्गं प्रणमपातु स्वाहा रोमानिमेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु सौमारे पश्चिमे पातु वायव्ये चापि राजिता वाराहि च उत्तरोष्टे पातु न हिंसिंहं ऊर्ध्वं पातु महालक्ष्मी पाताले शारदावतु अष्टो शक्तयः पाण्डु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजारक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्यैकथितम् देवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरं शूरं शतायुषम् निर्धरो धनमाप्नोति कवचस्याय पाठतः जपिवा मंत्रज ध्यावा श्री बघला मुखी पठे दिन कवचम निशानावतु यहाम ये काम मध्याने साधये मही तत ततः कामोपनोति सप्तरात्रेर शंक गुणं ध्यावासुराी रातों शक्ति सन्व कवचं ये तस्यासाधं च किञ्चन यं ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रेऽनवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालेन हरिद्रया लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुम् एकव्यं शद्धतिं यात् कवचं सहस्रदगं पठित्वा पठते तु कवचम् चातुर्थिकं चिबांशरं स्तम्भयं जायते षत्व नात्रकार्याविचारण विवादे विजयं तस्य सङ्ग्रामे जयमाप्नुयात् श्मशाने च भयं नास्ति कवचं स प्रभावतः नवनीतं चाभिमन्त्रस्य स्त्रीणां महेश्वरी बन्धायां जायते पुत्र विद्याबलसमन्वितः ॐ नम इति ॐ ऐं ह्रीं क्लीं पीताम्बरदेव्यै नमः शिरो मे पातु ऐं ह्रीं श्रीं क्लीं पातु ललाटकं सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकध्वजम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहे द्वन्द्वं सदा जिह्वाम् पातु शीघ्रं वचो मम कण्ठदेशं मनः पातु वाञ्छतं बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा हृदयम् पातु सर्वदा अष्टाधिकचत्वारिंशत् दण्डाध्याबगलामुखी रक्षां करोतु सर्वत्र गृहिणे मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजसदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुम्बम् जानने सर्वदुष्टानाम पातुमे मे सर्वपञ्चदं वाचं मुखं पदापादं पादं परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेत् च सर्वदा पातु बुद्धिं पादतले मम पदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचिमे सदा सर्वाङ्गं प्रणमपातु स्वाहारो मानिमेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु कौमारी पश्चिमे पातु वायव्ये चापि राजिता वाराहि च उत्तरोष्टे पातु न हिंसिंहं वपुः ऊर्ध्वं पातु महालक्ष्मी पाताले रदावतु अष्टो शक्तयः साधु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजारक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्येकथितम् देवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरं शूरं शतायुषं निर्धरो धनमाप्नोति कवचस्याय पाठतः जपित्वा राजन्तु ध्यात्वा मुखिम् पठेदिदं हि कवचं निशानां नियमावतु यः यदत्कामयते कामम् माध्याह्ने साधये महीतले तत ततः सप्तरात्रे सप्तरात्रेण शङ्करी गुरुन् धात्वा सुराम् पीत्वा रात्रौ शक्ति समन्वितः कवचं यः पठेद् देवि तस्यासाधं च किञ्चन यं ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् नवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालीन हरिद्रया लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुम् एकव्यं यात् कवचं सहस्रदगं पठित्वा पठदेतु कवचं चातुर्थिकं दिवांशरं स्तम्भजायते षत्वो नात्रकार्याविचारण विवादे विजयं तस्य सङ्ग्रामे जयमाप्नुयात् श्मशाने च भयं नास्ति कवचं प्रभावतः नवनीतं चाभिमन्त्रस्य स्त्रीणां दद्यामहेश्वरी बन्धायां जायते पुत्र विद्याबलसमन्वितः ॐ नम इति ॐ ऐं ह्रीं क्लीं पीताम्बरदेव्यै नमः शिरो मे पातु ऐं ह्रीं श्रीं क्लीं पातु ललाटकं सम्बोधनपदं पातु श्री पीताम्बरानने श्रुतो मम रिपुं पातु नासिकां नाशकध्वजम् पातु गण्डो सदा ऐश्वर्यान्तरतु मस्तकम् देहे द्वन्द्वं सदा जिह्वाम् पातु शीघ्रं वचो मम कण्ठदेशम् मनः पातु वाञ्छतम् बाहुमूलकम् कार्यं साधद्वन्द्वं तु करो पातु सदा मम मायायुक्ता यथा स्वाहा हृदयं पातु सर्वदा अष्टाधिकचत्वारिविंशत् दण्डाध्या बगलामुखे रक्षां करोतु सर्वत्र गृहिणे मम सर्वदा ब्रह्माणस्त्राख्यनमनो पातु सर्वाङ्गे सर्वसन्धिषु मन्त्रराजसदा रक्षां करोतु मम सर्वदा ॐ ह्रीं पातु नाभिदेशं कटिं तु बगलावतु मुखं वर्णं ध्वजं पातु लिङ्गं मे मुष्कयुग्मगम् जानने सर्वदुष्टानाम पातुमे मे सर्वपञ्चदं वाचं मुखं पदापादं पादं परमेश्वरी जङ्घायुग्मे सदा पातु बगला रिपुमोहिनी स्तम्भयेति पदं पृष्टं पातु वर्णं त्रया जिह्वाया वर्णद्वयं पातु गुल्भूमे कीलयेत् सर्वदा पातु बुद्धिं पादतले मम विनाशयपदं पातु पादाङ्गुल्यो नखानि मे हरिं बीजं सर्वदा पातु बुद्धिर्यं च वाचिमे सदा सर्वाङ्गं प्रणमपातु स्वाहामेवतु ब्रह्माणि पूर्वदले पातु अग्नेयां विष्णुवल्लभा माहेशे दक्षिणे पातु चामुण्डा रक्षसेवतु कौमारी पश्चिमे पातु वायव्ये चापि राजिता वाराहि च उत्तरोष्टे पातु नारहिंसिंहं वपुः ऊर्ध्वं पातु महालक्ष्मी पाताले रदावतु अष्टो शक्तयः पाण्डु साधुराश्च महावाह राजद्वारे महादुर्गे पातु मां गणनायकः श्मशाने जलमध्ये च भैरवश्च सदावतु द्विभुजा रक्तवसना सर्वाभरणभूषता योगिन्यः सर्वदा पातु महारण्ये सदा मम इत्येकदिदम् देवि कवचम् परमाद्भुतम् श्रीविश्वविजयम् नाम कीर्तिश्रीविजयप्रदम् अपुत्रो लभते पुत्रम् धीरं शूरं शतायुषम् निर्धरो धनमाप्नोति कवचस्याय पाठतः जपित्वा मन्त्रराजन्तु ध्यात्वा श्रीबलामुखिं पठेदिदं हि कवचं निशानां नियमावतु यः यदत्कामयते कामम् माध्याह्ने साधये महीतले तत ततः कामोप्नोति सप्तरात्रेण शङ्करि गुरं धात्वा सुरां पीत्वा रात्रौ शक्ति समन्वितः कवचं यः पठेद्देवि तस्यासाधं च किञ्चन यं ध्यात्वा जपे मन्त्रं सहस्रं कवचं पठेत् त्रिरात्रे त्रिरात्रेऽनवश्यं यातु मृत्यो तन्नात्र संशयः लिखित्वा प्रतिमां शत्रुः सदालेन हरिद्रजा लिखित्वा हृदि तन्नवादं तं ध्यात्वा प्रजये मनुम् एकविंशद्धतिं यात् कवचं सहस्रदगं पठित्वा पठदेतु कवचम् चातुक स्तंभ जायते शो नात्र कार्याचारण विवाद विजय तस् संग्रा जजमायात शमशाने भयम नास्ती कवचंस प्रभाव नवनीत चाभिम्स स्त्रीनाद्यामहश्वरी बंधायां जायते से पुत्र विद्या बल नमः इति